स्वस्मिन्नस्य शिवां स्वयं श्रीमन्नभीष्टवदत्वामस्मि शरणङ्गतः यदतिरकावदानमोपराधं प्रलपयिष्यं क्षमस्व निखिलं देव नदास्ति हरप्रभो देवदेव जगन्नाथ पुण्यश्रवणकीर्तना सप्ताह श्रवणं देवा सफलं कुरु सर्वथा संसार सागरे मग्नं दीनं मां करुणानिधे कर्मग्राह गृहीतांगं मामुद्धर भवार्णवात् श्रीमद्भागवताख्योऽयं प्रत्यक्ष कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव सुखरूप प्रबोधज्ञा सर्वशास्त्र विशारद एतत्कथा प्रकाशेन पदज्ञानं यपोहये जन्माद्यस्येतोऽन्वयान्तरदशार्थेष्वभिज्ञराट् एते ब्रह्मभूताय आत्मवये पुनरावृत्ये पुरीं यवनचेष्टितां हत्वा म्लेच्छबलं निन्ये तदीयं द्वारकां धनं नीयमाने धनेको विहीनृभिश्चे अच्युतचोदितैः आजगामजरासन्दः त्रयोविंशत्यनीकपः विलोक्य वेगरवसं रिपुसैन्यस्य माधवौ मनुष्यचेष्टामापन्नौ राजन् दुद्रुगतौ द्रुतं विहाय चित्तं प्रचुरम् अभीतौ भीरुभीतवति पद्भ्यां पद्मपलाशाभ्यां चेरतु बहुयोजनं पलायमानौ तौ दृष्ट्वा मागतप्रगसन् बली अन्वधावत्ततानीकैः ईशयोः अप्रमाणविते प्रधृत्य दूरं संश्रान्तौ तुङ्गमारुगतां गिरिं प्रवर्षणाख्यं भगवान् नित्यदा यत्र वर्षति गिरौ निलीनौ आज्ञायेनाधिगम्य पदं नृपे तदाह गिरिमेधौभिः समन्तादग्निमुत्सृजन्नि तत उत्पत्य तरसा दह्यमा तटादुपौ दशैकयोजनोत्तुङ्गात् निपेततुरधो भुवि చిన్న భాగం కట్టున్నాడు అలక్ష్యమాణౌ రిపుణా సానుగేన యదుత్తమౌ స్వపురం పునరాయాతౌ సముద్రపరిగాం నృపే సోపి దగ్ధా వితిమృషామన్వానో బలకేశవౌ బలమాకృష్య సుమహన్నే మగధాన్మాగధౌ యేయౌ ఆనృష్టాధిపతి శ్రీమాన్ రైవతో రేవతీం సుతాం ब्रह्मणा चोदितप्रादाते बलायेति पुरोदितं भगवानपि गोविन्दः उपयेमे कुरुत्रः वैदर्भीं विष्पगततां श्रियो मात्रां स्वयंवरे प्रमथ्यतरसाराज्यश्चल्वादीनि चैत्यपक्षकान् पश्यतां सर्वलोकानां साक्ष्यपुत्रसुधामिव राजोवाच भगवान् विष्पगततां रुक्मिणीं रुचिराननां राक्षसेन विधानेन उपयेमे इति श्रुतं भगवन्ने श्रोतुमिच्छामि कृष्णस्य अमिततेजसः यथा मागधशाल्वादि जित्वा कन्यामुपासरति ब्रह्मन् कृष्णकथा पुण्या माध्वीर्लोकमलापः को नु तृप्येत शृण्वानः श्रुतज्ञो नित्यनूतनाः श्रीष्ववाच राजासीत् विष्पको नाम विदर्भाधिपतिर्महान्
तस्य पञ्चाभवन् पुत्रा कन्यैका च वरानना रुक्म्यग्रजः रुक्मरतः रुक्मबाहुरनन्तरा रुक्मकेशो रुक्ममाली रुक्मिण्येषां स्वसा सती सोपश्रुत्य मुकुन्दस्य रूपवीर्यगुणश्रियः गृहागतैर्गीयमानाः तं मेने सदृशं पतिं तां बुद्धिलक्षणौदार्यरूपशीलगुणाश्रयां कृष्णश्च सदृशीं भार्यां समुद्धोढुं मनोददे बन्धूनामिच्छतां दातुं कृष्णाय भगिनीं नृवे ततो निवार्य कृष्णद्विटे रुक्मीशैत्यमन्यते तदवेत्ये असितापाङ्गी वैदर्भी दुर्मनाभृशं विचिन्त्याप्तं द्विजं कञ्चिति कृष्णाय प्राहिणोद्धृतं द्वारकां स समभ्यत्ये प्रतिहारि प्रवेशितः तस्य राज्यं पुरुषम् आसीनं काञ्चनासने दृष्ट्वा ब्रह्मण्यदेवस्तम् अवरुध्य निजासनाति उपवेश्ये अर्घयाञ्चक्रे यतात्मानं दिवोकसः तं भुक्तवन्तं विश्रान्तं उपगम्य सतां गति पाणिना विमृशन् पादौ अव्यग्रः तमपृच्छते कच्चिति द्विजवरश्रेष्ठे धर्मस्ते वित्तसम्मतः वर्तते नातिकृच्छ्रेणे सन्तुष्टमनसः सदा सन्तुष्टो यर्हि वर्तेते ब्राह्मणो येन केनचिति अगीयमानस्वाद्धर्माते सत्यस्य अखिलकामदुते असन्तुष्टो असकृल्लोकानाप्तस्य विदुरेश्वरः अकिञ्चनोऽपि सन्तुष्टे शेते सर्वाङ्गविज्वरः विप्रां स्वलाभसन्तुष्टानि साधून् भूतसुहृत्तमा निरहङ्कारिणः शान्तानि नमस्ये शिरसा अतगति कच्चिद्वक्कुशलं ब्रह्मन्ये राजतो यस्य हि प्रजाः सुखं वसन्ति विषये पाल्यमानाः समैप्रियाः यतस्तमागतो दुर्गं नित्येद्येह यदिच्छया सर्वं नो ब्रूहि अगुह्यं चेते किं कार्यं करवामते एवं सम्पृष्टः ब्राह्मणं परमेश्वरिणा लीलागीतदेहेन तस्मिन् सर्वम् अवर्णयत् रुक्मिण्युवाचे श्रुत्वा गुणान् भुवनसुन्दरशिवकां ते विजित्य कर्णविवरैः हरतो प्रतापं रूपं दृशां दिशिमताम् अखिलात्मलाभं तय्यच्युता विशति चित्तम् अपत्रपम् मे वाक्त्वा मुकुन्दमगति कुलशीलरूपविद्याद्वयो द्रविणधाम विरात्मतुल्यं धीरापतिं कुलवती न वृणीतकन्या काले नृसिंहा नरलोकमनोभिरामं तन्मे भवान् खलु वृतपतिरङ्गजायाम् आत्मार्पितश्च भवतोऽत्र विभो विदेहि पावीरभागमभिमर्शतु चैत्यारात् गोमायुवन् मृगपते बलिम् अम्बुजाक्षा पूर्तिष्ठदत्तनियमव्रतदेव विप्रकुर्वर्चनादिनिरलं भगवान् परेशः आराधितो यदि गदाग्रज एत्यपाणिं गृह्णातु मे न तमघोषसुतादयोन्ये शोभाविनित्वमजितोत्वखने विदर्भान् गुप्तस्वमेत्य पुतनापतिविपरीतः निर्मत्य चैत्यमगधेन्द्रबलं प्रसह्ये मां राक्षसेन विधिनोद्व वीर्यशुल्काम् अन्तःपुरान्तरचरीमनिहत्य बन्धूनि त्वामुत्सहे कथमिति प्रवदाम्युपायम् पूर्वेद्युरस्ति महती कुलदेवी यात्रा यस्यां बहिर्नववधूर्गिरिजामुपेयाते यस्याङ्घ्रिपङ्कजरजस्नपनं महान्तः वाञ्छन्मापतिरिवात्मतमोपहत्यै यर्यम्बुजाक्षा न लभेऽभवत्प्रसादं जह्यामसून् व्रतकृशान् शतजन्म विद्याते ब्रह्मण उवाचे इत्येते मुख्यसन्देशाः यदुदेवे मया कृताः विमृश्य कर्तुं यच्चात्रे क्रियतां तदनन्तरम् इति श्रीमद्भागवते महापुराणे दशमस्कन्धे रुक्मिण्युद्वादप्रस्तावे द्विपञ्चाशत्तमोऽध्यायः प्रयुज्य पाणिना पाणिमुद्रां रत्नमुद्रोकशोभिना तां देवमायामिव वीरमोहिनीं सुमध्यमां कुण्डलमण्डिताननां श्यामां नितम्बार्पितरत्नमेखलां यञ्जस्तनीं
कुन्तलशङ्कितीक्षणा शुचिस्मिता बिम्बकलाधरद्युरीशोणायमानद्विजकुन्दकुड्मलां कदा चरन्ति कलहंसगामिनी शिञ्जत्कलानूपुरधामशोभिना विलुप्य वीरामुमुहुः समागताः यशस्विनः तत्कृतकृच्छयार्दिताः यां वीक्षते नृपदयः तदुदारहासं व्रीडावलोकगतचेतस उज्झितास्त्राः पेतुक्षितौ गजरताश्वयुता विमूढाः यात्राक्षरेण हरये अर्पयति प्रशोभां सैवं शनैश्चलयति जलपद्मकोशौ प्राप्तिं तदा भगवतः प्रसवीक्षमाणा उत्सार्य वामकरदैः अलकान् अपाङ्गैः प्राप्तान् निरीक्षत नृपान् ददृशे अच्युतं सा ददृशे अच्युतं सा उत्सार्य वामकरदैः अलकान् अपाङ्गैः प्राप्तान् निरीक्षत नृपान् ददृशे अच्युतं सा ताम्राजकन्यां रतमारुक्षतीं जहार कृष्णो दिशतां समीक्षितां रथं समारुह्य सुपर्णलक्षणं राजन्यचक्रं परिभूय माधवः ततोऽयौ रामपुरोगमीशनैः श्रीबालमध्यादिव भागहृद्दरी तं मानिनस्वाभिभवं यशक्षयं परे जरासुन्दवसानसेगिरि अबोधिकस्मान् यशाप्तदन्दनां बोधयुक्तं केसरिणां मृगैरिवे பார்த்தவனே அப்படி அவளை தூக்கி போயிட்டானா அது மாதிரி கிடுகிடுன்னு படிக்கட்டுமா இந்த அவர் தூக்கி பண்ணாங்க மெதுவாக படிக்க கூடாது போறான் பகவான் ஸ்ரீ அஜானம் சோகம் ஆத்மசோஷ விமோகனம் தத்வஜானேன நிர்கிருத்ய ஸ்வஸ்தாபவ சுச்சிஸ்மிதி श्रीष्पवाजे एवं भगवता तन्वी कामेन प्रतिबोधिता वैमनस्यं परित्यज्ये मनोहृत्या समाददे प्राणावशेषोत्सृष्टः दिग्भिः अतवलप्रभः स्मरन् निरूपकरणं विततात्ममनोरथः चक्रे भोजकटं नामे निवासाय महत्पुरम् अहत्वा दुर्मतिं कृष्णम् अप्रत्युह्य विवीयसि पुण्डिनं न प्रवेक्ष्यामीति उक्त्वा तत्र अवसदृशा भगवान् भीष्मकसुताम् भगवान् भीष्मकसुतामेवं निर्जित्य भूमिपाले पुरमानीय विधिवत् उपयेमे कुरुद्धः तदा महोत्सवो नृणां यद् कुर्यां गृहे गृहे अभूते अनन्यभावानां कृष्णे यदुपतो नृपे अराणार्यश्चमुदिताः प्रमृष्टमणिकुण्डलाः पारिवर्गमुपाचक्रुः वरयोः चित्रवाससो सा वृष्णिपुरी उत्तभितेन्द्रकेतुभिः विचित्रमाल्याम्बररत्नतोरणैः बभौ प्रतिद्वारी उपकृतमङ्गलैः आपूर्णकुम्भागुरुधूपदीपकैः तमार्गामदच्युद्भिः आहूतपृष्ठभूभुजां कदैः द्वासु परामुष्टरम्भापूपशोभिता पुरुषञ्जयकैकेय विदर्भयतु कुन्तया मितो मुदिरे तस्मिन्ने सम्भ्रमात् परितापितान् रुक्मिण्याहरणं श्रुत्वा गीयमानं ततस्ततः राजानो राजकन्याश्चे बभूवुः वृषविस्मिताः द्वारकायामभूत् राजन्ने महामोदपुरौकसां रुक्मिण्या रमयोपेतं दृष्ट्वा कृष्णं श्रियपतिं द्वारकायामभूत् राजन्ने महामोदः पुरौकसां रुक्मिण्या रमयोपेतं दृष्ट्वा कृष्णं श्रियपतिम् इति श्रीमद्भागवते महापुराणे पार्वतीयां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिण्युद्वाहि चतुःपञ्चाशत्तमोऽध्यायः श्रीहरे नमः श्रीहरे नमः இன்னைக்கு பகவத் சங்கல்பம் பட்டு கொடுத்துன்னு கேட்கணுன்றது கல்யாணம்
ब्रह्मण्यस्नेव तन्यस्ने तपिता सत्यकेशवा मुक्तिर्नाज्ञा विविद्युक्ता भगवत्सन्दर्भाभ्याः सत्यं कथं मम विभाषितप्रणप्ना योगेश्वर आदिवेश अमरदुर्गाभ्याः स्वाम्यां वदुभ्याजपी कान्मेन दृष्टेयज्ञावा पितामहस्तुतानि
मणिमण्डविकासुरङ्गवर्तुवो पगलेनानि कदा कदानि पश्यन् तदीन परिक्रमो मुकुन्दः तदीनस्तव पादुके विकारः जरेण भारतं निमित्तं युवयो सिद्धमनन्यतन्त्रपूर्णो दुष्टसत्त्वे कवने चेतसि मामके मुकुन्दः मृगया विहारमित्यन् भवते मातृवासुके पदाभ्यां रमया जगदामवित्रयाणाम् अवने देवि पदावनि त्वयैव अतिगम्य नमो विधम्यानाम् अभिगन्धा भवति स्वयं मुकुन्दः रसा भवति तदादितस्थिते विहृदको विपदस्पृशा भवत्या वयोर्मधुवैरिपावरक्षे त्वरदीनां गतिनामनन्ति सन्तः शिरसा पदेन चत्वा हरिमुद्देश्य मुकुन्द पादुके द्वौ अवरोहरि पश्चिमपदात्वात् अतिरोहत्यनन्तदेव पूर्वतः महेश पदेश्य चैत्रयात्रा विविधान्तः पुरवापुराव्यतिष्ठः नीलं मणिपादुके भवत्या रमदेवत्मनिरङ्गसार्वभौमः संहननं प्रसक्तलास्यं चरवित्वामधिरुह्य रङ्गनाथः रणयो परस्य पुंसः तदनुग्राह्य विहारभक्तदेवा शिरसो मणिपादुके श्रीणां मनसो वा मम भूषणं तमेका हृदया मधुवैरिपादरक्षे कठिने चेदसि मामके विहर्तुम् अपुरेषु दिवौकथां विहर्ते भवतीरत्नविधं सुरेषु योग्यामरणद्वयमल्पकस्य सौरेः शरदम्बोर्गचाधुरी तुरीणं नकटासुरताडने विमुक्तं तव शक्त्या किल पादुके ददासि पुरसुचोरङ्गशयस्य शेषात् आसान सिंहासनमारुरुक्षो मध्ये निदानं मणिपादुके लीलापदन्यासकीं प्रपद्ये आप्ताधिकारा पदय प्रजानाम् उत्तम सितामुत्तमपादुके त्वां केचिदो स्वैरविकारकाले संयोजयन्त्यनुविधरोजयुग्मे मणिपादरक्षे लीलागतिं रङ्गशयस्य पुंसः कामयन्तो नवनर्पयन्ते सत्कारहाराणि व्यूहानुपूर्वी रुचिरां विहारान् पदक्रमेण प्रतिपद्यमानान् दर्शिनेद्यं मणिपादुकेकं मुरत्रियो मूर्तिरिवत्रियोगी वन्देषु वन्देषु महत्स्ववित्वं नीरङ्गसंशेषवती मुरारेः नाथं किल पादुकेन स्वाभाविकं दर्शयति प्रभावं प्रभाविशेषां सभया समेतां प्रवर्तमानां जगतो विभूत्यै अपरिमि नित्यं मणिपादुकेकाम् आकस्मिकीं रङ्गपदे प्रदत्तीं मुखावसानाम् उपदावशान्त्यै सुखावगाहां गतिमुद्वहन्ति मध्यामि सौरे बलवाहिनीः निम्ने कुलुङ्केषु गतिं विशेषां सह प्रयाता सततं प्रयाणे प्राप्तासने संसृतपादपीडा अनन्तनीया जगदेन भूम्ना तायेव दौरे मणिपादुकेकम् अडस्पृशारङ्गपतिर्भवत्या विचक्रमे विश्वमिदं शनेन तस्य मन्ये मणिपादरक्षे तयेव विद्यानुगुरुप्रमत्वम् सञ्चारयन्ति वदमन्वतिष्ठः सहायकृत्यं मणिपादरक्षे मातसमेका मनुवं सर्वोऽसो गोवायदो गौतमधर्मदारान् सपत्नयिष्यन् आरोग्यदास्यम् अपरुह्यशतक्षणेन उत्तानभूमिषु पुनर्मणिपादरक्षे विश्राम्यते कैविकारवतेन नौरिणे विक्राम्य भूमिमखिलां बलिना प्रतिष्ठां देवे पदागणिदिवं परिमातुकामे आगीततो विजयनगरस्य करोपदावान् संरक्षितं परतरोऽनुवर्यभूत्वं सर्गमानसकृद्विधि सम्प्रयुक्ता शुद्धिं परामणि जगाम शिवत्वहेतुं नर्गादिराजपदरक्षनिकीतुशीला गङ्गा बभूव भगवतीयपदावसेने वृत्तिं गवां जनयितुं भजता विहारान् कृष्णेन रङ्गरसिकेन कृताश्रयायाः पञ्चानदत्पवतता मणिपादरक्षे वृन्दावनं तव विनन्दनतुल्यमाने मालत्रयीमयतया चरणप्रमाणे देवी क्रमेषु